ॐ महे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः यजस्वामानि यजोगुंषि साहि श्रीरमृता सता वागर्थाग् सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीचरणानां सर्वेषां जगद्गुरूणां कृपया वेदाध्ययनं सम्पूर्णं जाते। ऋग्वेदः यजुर्वेदः तत्र अपेक्षिताः सामवेद अथर्ववेदाश्च यदि सम्पूर्णतया चतुर्वेदपारायणमपि सञ्जातमेव वर्तते। अस्य माणवकस्य अस्य प्रणवाख्यस्य सुब्रह्मण्यशर्मणः अयं विशेषतः आशीर्वादः दीयते। तेन तावत् परम्परया इदं वेदाध्ययनं सञ्जातं वर्तते। बहोः कालात् पूर्वमेव पितृस्थाने तेषां नास्ति। पितामहस्थाने मातृपितामह प्रपितामहयोः वर्गे रामसुब्रह्मण्यः इति दौहित्रस्य पौत्रः। एवं गोपालकृष्णशास्त्रिणः पितुः पितामहस्य सम्पूर्णवेदाध्ययनसम्पन्नौ तेषां कृपया तेषां वर्गे तस्य पुत्रौ इदानीं विद्यमानः अत्र शीघ्रमेव वयसि एकेनैव पदेन सर्वमपि अध्ययनं समाप्य लौकिकविद्यामपि समाप्य सर्वस्थाने इदानीं पूज्यः वर्तते। श्रीचरणानां सर्वेषां अनुग्रहपात्रं च भवति। सः तावत् इदानीं ऋग्वेदं पूर्णतया अधीतं। यजुर्वेदे च घनान्त अध्ययनं जातं। तत्र सर्वेषाम् अध्यापनमपि करोति। यदा वेदः आरब्धः तदा एव तेन सह अध्ययनमपि आरब्धं वर्तते इति तादृशं पाण्डित्यं तादृशं लालित्यं च वर्तते इति तस्य कृपा एव मुख्यभूता। सः इदानीं वेदाध्ययनं सम्पूर्णं कृत्वा अङ्गाध्ययनमपि आरब्धम्। अनन्तरं वेदान्तशास्त्र तर्कशास्त्रयोः मीमांसाशास्त्रस्य च अध्ययनं कुर्वन्नेव इदानीमपि वर्तते। इदानीं पठन्नेव वर्तते। मन्निकटे च वेदभाष्यं पठन् मन्निकटे तत्र प्रवचनादिकमपि कुर्वन्नस्ति। सः प्रवचनपटुश्च वर्तते। सर्वेषां विषयाणाम् आङ्ग्लभाषायाम् उपन्यासमपि कुर्वन्नस्ति। तस्य विद्यातीर्थ तत्र यस्य निःश्वसितं वेदाः यो वेदेभ्यो अखिलं जगत् नर्ममे त्वमहं वन्दे विद्यातीर्थमहेश्वरम् इति श्रीचरणानाम् अनुग्रहपात्र चतुर्वेदभाष्यतां तेषां गुरवः विद्यातीर्थमहेश्वरः। तन्नाम्ना विद्यातीर्थ इति तत्र सर्वेषामपि शास्त्राणाम् एवं शास्त्रज्ञस्य च उपकाराय बहु कालात् लौकिकविद्यया सह लौकिकं सामर्थ्यं सम्पाद्य वैदिकं च सामर्थ्यं सम्पाद्य सञ्जातः वेदभागः यः वर्तते सः सम्पूर्णतया वेदाध्ययनं जातं। शास्त्राध्ययनं च कुर्वन्नस्ति। अत एव मीमांसायां वेदान्ते न्याये च
सर्वैः पंडितैः सह नियुक्त्वा सर्वत्र नारायणगणपाठी इति गणपाठी एवं कृष्णमूर्तिगणपाठी इति मन्नाम सर्वेषां निकटे वेदाध्ययनं शास्त्राध्ययनं च कृत्वा सर्वदा वेदाध्ययने रतः यदा यदा एकं वाक्यं पठति तदा तत्र सर्वं स्फुरति इति प्रतिभावान् वर्तते इति तस्य अयं विशेषप्रज्ञा वर्तते। तस्मात् इतोपि अधिकं सर्वेषामपि पाण्डित्यं संलब्ध्वा सर्वेषु पंडितेषु मूर्धन्यत्वेन परिगणय्य सर्वेषाम् उपकारं कुर्वन्तु। एवं सर्वेषामपि शास्त्राध्ययने वासनां तत्र रुचिं च उत्पादयन्नेव वर्तते इति अयं प्रणवः सर्ववेदेषु शब्दखे पूर्वषु सर्वेषु वेदेषु यथा प्रणवः मूर्धन्यः तद्वदेव अयमपि सर्वेषां मूर्धन्यः भवतु इति आशीर्वादेन अहं तं संयोज्य पूर्णतया कटाक्षमपि करोमि इति